ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहं अश्वपूर्वां रथमध्यां हस्तिनाद प्रमोदिनीं श्रियं देवी उपहये श्रीमां देवी जुषतां काम सोस्मितां हिरण्य प्राकार मात्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं ईं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां व्रणे आदित्यवर्णे तपसोधिजातो वनस्पतिस्त्व वृक्षोथ बिल्व तस्य फलानि तपसानुदन्तु या अन्तरायाश्च बाह्या अलक्ष्मी उपैतु मां देवसख कीर्तिश्च मरणा सह प्रादुर्भूतो अस्मि राष्ट्रे अस्मिन् कीर्तिमृद्धिं ददातु मे क्षुतपिपासां मलां ज्येष्ठां अलक्ष्मीं नाश्याम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करिषिणीं ईश्वरीं सर्वभूतानां तामिहोपहये श्रियं मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यश कर्दमेन प्रजाभूता मयि संभव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकली तव समे गृहे निश्चह देवीं मातरं श्रियं वासय मे कुले आद्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहियाद्दाच्यमन्वहं सूक्तं पञ्चदशचं च श्रीकामः सततं जपेत् पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पादे पद्मं मयि सन्निधत्स्व पद्मानने पद्मौरु पद्माक्षि पद्मसंभवे तन्मे भजसि पद्माक्षि येन सौख्यं लभाम्यहम् अश्वदायं गोदायं धनदायं महाधने धनं मे जुषतां देवी सर्वकामश्च देहि मे पुत्रपौत्र धनं धान्यं हस्त्यश्वश्वतरीरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनमग्निर्धनं वायु धनं सूर्या धनं वसु धनमिन्द्रो बृहस्पतिर्वरुणो धनमश्विना वैनतेय सोमं पिब सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिना न क्रोधो न च मात्सर्य न लोभो नाशुभामति भवन्ति कृत्पुण्यानां भक्त्या श्रीसूक्तजापिनां सरसिजनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनमूर्तिकरी प्रसीद मह्यं विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं भूमिं नमाम्य अच्युतवल्लभां महालक्ष्म्यै च विघ्नहे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् आनन्दः कर्दमः श्रीदश्चिक्लीतिति विश्रुता ऋषयश्रिय पुत्राश्च श्रीदेविर्देवतामता ऋणरोगादिदारिद्रपापक्षुदपमृत्युवः भयशोकमनस्तापा नश्यन्तु मम सर्वदा श्रीवर्चस्वं मायुष्यम् आरोग्यम् माविधा शोभमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। ॐ